ओम श्री गुरुभ्यो नमः। ओम श्री कृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता अथ अथ द्वितीयोऽध्यायः सांख्ययोगः। संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरम् अर्जुन। क्लैब्यम् आस्मगमः पार्थ नैतत्त्वय्युपपद्यते। क्षुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप। श्री अर्जुन उवाच कथं भीष्ममहं पापं द्रोणं च मधुसूदनः। अर्जुन उवाच once again. अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदनः। इषुभिः कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन। कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन। इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपीह लोके। हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान्। न चैतद्विद्मः कतरन्नो गरीयः यद्वा जयेम यदि वा नो जयेयुः। यानेव हत्वा न जिजीविषामः ते वस्थिताः प्रमुखे धार्तराष्ट्राः। कार्पण्यदोषोपहत स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः। यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नं। न हि प्रपश्यामि ममापनुद्यात यच्छोकमुच्छोषणमिन्द्रियाणाम् आवाप्य भूमा वसपत्नं वृद्धम्। राज्यं राज्यं सुराणामपि चाधिपत्यं। सञ्जय उवाच एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तपः न योच्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे। तथा गता गतासूनगतासूंश्च नानुशोचन्ति पण्डिताः। न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः। न चैव न भविष्यामः सर्वे वयमतः परं। देहिनोऽस्मिन् यथा यथा देहिनोऽस्मिन् यथा देहे देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरः प्राप्तिः धीरस्तत्र न मुह्यति। मात्रा मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण शीतोष्णसुखदुःखदाः अवाप्य आगमा आगमापायिनो नित्याः। तां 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 स्थितिक्षस्व स्वभारत तां स्थितिक्षस्व भारत। यं भारत। हि नो यं हि नो यद्य यं हि नो व्यथयद्येते पुरुषं पुरुषर्षभ। पुरुषं समदुःख पुरुषभ समा दुःखसुखं धीरं सोमृतत्वाय कल्पते। That's it. very good, wonderful, good practice system.